शिक्षापत्री नामावली। ॐ श्रीकृष्णचिन्तकाय नमः। ॐ शिक्षापत्रीलेखकाय नमः। ॐ धर्मकुलपुत्रगृहीत्रे नमः। ॐ मुकुन्दानन्दादिसम्बोधकाय नमः। ॐ सदवादिसम्बोधकाय नमः। ॐ सदाशिषप्रदाय नमः। ॐ सर्वजीवहितकराय नमः। ॐ सदाचारविधात्रे नमः। ॐ असदाचरणनिषेधकाय नमः। ॐ शिष्यानुवर्तनविधात्रे नमः। ॐ प्राणिहनननिवारकाय नमः। ॐ यज्ञहिंसानिषेधकाय नमः। ॐ मनुष्यहिंसानिवारकाय नमः। ॐ आत्महत्यानिषेधकाय नमः। ॐ देवमांसादिनिषेधकाय नमः। ॐ अङ्गच्छेदनिषेधकाय नमः। ॐ स्तेनकर्मनिषेधकाय नमः। ॐ व्यभिचारादिनिषेधकाय नमः। ॐ अग्राह्यान्ननिषेधकाय नमः। ॐ मिथ्यापवादनिषेधकाय नमः। ॐ देवतादिनिन्दानिषेधकाय नमः। ॐ निवेदितसुरामांसनिषेधकाय नमः। ॐ शिवालयादिदर्शनविधात्रे नमः। ॐ वर्णाश्रमधर्मरक्षकाय नमः। ॐ भक्त्यादिपतननिवारकाय नमः। ॐ द्रोहजनकसत्यवचननिषेधकाय नमः। ॐ चोरादिसङ्गवर्जकाय नमः। ॐ स्त्र्यादिलोलुपसङ्गनिषेधकाय नमः। ॐ अवतारखण्डनशास्त्रनिषेधकाय नमः। ॐ अगालितपयःपानादिवर्जकाय नमः। ॐ अभक्ष्यौषधनिषेधकाय नमः। ॐ वर्जितस्थानमलादिनिषेधकाय नमः। ॐ अद्वारगमनादिनिषेधकाय नमः। ॐ स्त्रीमुखाज्ञानवार्तानिषेधकाय नमः। ॐ गुरुवाद्यपमाननिषेधकाय नमः। ॐ सत्समागमविधात्रे नमः। ॐ गुरुवाद्युपगमननिरूपकाय नमः। ॐ दूषितवस्त्रधृतिनिषेधकाय नमः। ॐ धर्मरहितभक्तिवर्जकाय नमः। ॐ मन्दिरपुंस्त्रीस्पर्शनिषेधकाय नमः। ॐ मालोर्ध्वपुण्ड्रधारणविधात्रे नमः। ॐ गोपीचन्दनतिलकविधात्रे नमः। ॐ कुङ्कुमादिचन्द्रकधारयित्रे नमः। ॐ सच्छुद्रमालादिधारयित्रे नमः। ॐ तदितरमालाचन्द्रकधारयित्रे नमः। ॐ कुलप्राप्तरुद्राक्षादिधारयित्रे नमः। ॐ हरिहरैक्यबोधकाय नमः। ॐ आपद्धर्ममुख्यत्वग्रहणनिषेधकाय नमः। ॐ प्रत्युषनिद्रात्यागविधात्रे नमः। ॐ दन्तधावनादिविधिविधात्रे नमः। ॐ आसनशुद्ध्यादिबोधकाय नमः। ॐ सचन्द्रकोर्ध्वधारयित्रे नमः। ॐ मानसपूजाविधात्रे नमः। ॐ अष्टाक्षरमन्त्रजपविधात्रे नमः। ॐ आत्मनिवेदिपूजाविधात्रे नमः। ॐ मूर्तिपूजनविधात्रे नमः। ॐ स्तोत्रपाठादिविधात्रे नमः। ॐ हरिनिवेदितभोजनविधात्रे नमः। ॐ निर्गुणभक्तबोधकाय नमः। ॐ कृष्णानर्पितभक्षणवर्जकाय नमः। ॐ असक्तविग्रहदानविधात्रे नमः। ॐ आचार्यदत्तमूर्तिसेवाविधात्रे नमः। ॐ सायन्तननामसङ्कीर्तनविधात्रे नमः। ॐ सादरकथाश्रवणादिविधात्रे नमः। ॐ संस्कृतादिग्रन्थाभ्यासविधात्रे नमः। ॐ गुणानुरूपकर्मविनियोजकाय नमः। ॐ सेवकपरिपालनविधात्रे नमः। ॐ गुणानुरूपभाषणाय नमः। ॐ ज्येष्ठसम्मानविधात्रे नमः। ॐ मर्यादोपवेशननिरूपकाय नमः। ॐ स्वाचार्यविवादनिषेधकाय नमः। ॐ आचार्यानुगमनविधात्रे नमः। ॐ धर्मरहितकर्मनिषेधकाय नमः। ॐ महद्धर्मग्राहकाय नमः। ॐ गुह्यवार्ताप्रकटनिषेधकाय नमः। ॐ चातुर्मास्यनियमधारकाय नमः। ॐ कथादिनियमविधात्रे नमः। ॐ साष्टाङ्गप्रणामविधात्रे नमः। ॐ एकादशीव्रतादिविधात्रे नमः। ॐ उपवासदिवानिद्रावर्जकाय नमः। ॐ विठ्ठलेशव्रतोत्सवनिर्णयविधात्रे नमः। ॐ विठ्ठलेशसेवारीतिग्राहकाय नमः। ॐ द्वारिकादितीर्थयात्राविधात्रे नमः। ॐ पञ्चदेवानुमोदकाय नमः। ॐ भूताद्युपद्रवनिवारकाय नमः। ॐ ग्रहणकालीनकर्मविधात्रे नमः। ॐ सूतकपातककर्मविधात्रे नमः। ॐ जन्माशौचादिपालयित्रे नमः। ॐ ब्राह्मणक्षत्रियकर्मबोधकाय नमः। ॐ वैश्यशूद्रकर्मबोधकाय नमः। ॐ आह्निकादिकर्मविधात्रे नमः। ॐ प्रायश्चित्तकर्मविधात्रे नमः। ॐ चतुर्वेदादिस्वीकर्त्रे नमः। ॐ भगवद्गीतादिस्वीकर्त्रे नमः। ॐ याज्ञवल्क्यस्मृतिस्वीकर्त्रे नमः। ॐ अष्टशास्त्रश्रवणविधात्रे नमः। ॐ आचारादिशास्त्रनिरूपकाय नमः। ॐ दशमादिस्कन्दमाहात्म्यबोधकाय नमः। ॐ भक्तिशास्त्रादिनिरूपकाय नमः। ॐ रामानुजभाष्यस्वीकर्त्रे नमः। ॐ प्रधानवाक्यनिरूपकाय नमः। ॐ शास्त्ररहस्यनिरूपकाय नमः। ॐ धर्मादिस्वरूपनिरूपकाय नमः। ॐ वैराग्यादिस्वरूपबोधकाय नमः। ॐ जीवस्वरूपनिरूपकाय नमः। ॐ मायास्वरूपनिरूपकाय नमः। ॐ ईशस्वरूपबोधकाय नमः। ॐ उपास्यस्वरूपबोधकाय नमः। ॐ राधाकृष्णादिस्वरूपबोधकाय नमः। ॐ नरनारायणादिस्वरूपबोधकाय नमः। ॐ राधादिभक्तनिवासनिरूपकाय नमः। ॐ स्वरूपभेदनिषेधकाय नमः। ॐ भगवद्भक्तिविधात्रे नमः। ॐ भक्त्यादिमाहात्म्यबोधकाय नमः। ॐ कृष्णेतरध्याननिषेधकाय नमः। ॐ ब्रह्मरूपभक्तिविधात्रे नमः। ॐ दशमस्कन्धश्रवणादिविधात्रे नमः। ॐ दशमस्कन्धादिपुरश्चर्याविधात्रे नमः। ॐ कष्टादिस्वपररक्षाविधात्रे नमः। ॐ यथाशक्त्याचारादिविधात्रे नमः। ॐ मुक्तिस्वरूपविधात्रे नमः। ॐ साधारणादिधर्मबोधकाय नमः। ॐ आचार्यधर्मबोधकाय नमः। ॐ क्रौर्यादिकर्मनिषेधकाय नमः। ॐ प्रतिभूत्वकर्मनिषेधकाय नमः। ॐ शिष्यधान्यविक्रयनिषेधकाय नमः। ॐ गणेशादिपूजनविधात्रे नमः। ॐ मुमुक्षुदीक्षाविधात्रे नमः। ॐ आचार्यकर्तव्यविधात्रे नमः। ॐ लक्ष्मीनारायणादिसेवाविधात्रे नमः। ॐ अन्नार्थिसम्भावनविधात्रे नमः। ॐ सद्विद्याप्रवर्तकाय नमः। ॐ आचार्याकर्मविधात्रे नमः। ॐ आचार्याणीधर्मविधात्रे नमः। ॐ विधवास्पर्शनिषेधकाय नमः। ॐ योषिद्दाननिषेधकाय नमः। ॐ राजस्त्रीप्रसङ्गनिषेधकाय नमः। ॐ अतिथिसत्कारविधात्रे नमः। ॐ मात्रादिसेवाविधात्रे नमः। ॐ यथाशक्त्युद्यमविधात्रे नमः। ॐ आयव्ययनिरूपकाय नमः। ॐ पशुपालनविधिबोधकाय नमः। ॐ आदानप्रदाननियमविधात्रे नमः। ॐ ससाक्ष्यवैवाहिककार्यविधात्रे नमः। ॐ व्ययस्वरूपनिरूपकाय नमः। ॐ आयव्ययलेखविधात्रे नमः। ॐ दशांशाद्यर्पणविधात्रे नमः। ॐ व्रतोद्यापननिरूपकाय नमः। ॐ श्रावणी शिवपूजनविधात्रे नमः। ॐ आचार्यर्णनिषेधकाय नमः। ॐ दर्शनार्थिपरान्ननिषेधकाय नमः। ॐ निर्णितधनप्रदानबोधकाय नमः। ॐ आपद्देशत्यागविधात्रे नमः। ॐ अनुकूलदेशनिवासाय नमः। ॐ विष्णुयागादिविधात्रे नमः। ॐ महोत्सवकर्मादिविधात्रे नमः। ॐ राजकर्तव्यविधात्रे नमः। ॐ राज्यस्वरूपवर्णनाय नमः। ॐ पातिव्रत्यधर्मबोधकाय नमः। ॐ परप्रसङ्गनिषेधकाय नमः। ॐ नाभ्यादिप्रदर्शननिषेधकाय नमः। ॐ भूषणादिधृतिनियमविधात्रे नमः। ॐ विधवाकृष्णसेवाविधात्रे नमः। ॐ परपुरुषस्पर्शनिषेधकाय नमः। ॐ शिशुस्पर्शादिदोषनिषेधकाय नमः। ॐ परपुरुषाध्ययननिषेधकाय नमः। ॐ स्वनिर्वाहधनदाननिषेधकाय नमः। ॐ सकृदाहारविधात्रे नमः। ॐ विकृतवेषनिषेधकाय नमः। ॐ गर्भपातिनीसङ्गनिषेधकाय नमः। ॐ एकान्तयुवकसङ्गनिषेधकाय नमः। ॐ होलाखेलनादिनिषेधकाय नमः। ॐ निर्वस्त्रस्नानवर्जकाय नमः। ॐ रजोदर्शनकालस्पर्शवर्जकाय नमः। ॐ वर्णिस्त्रीस्पर्शादिनिषेधकाय नमः। ॐ स्त्रीवार्तादिनिषेधकाय नमः। ॐ स्त्रीप्रतिमास्पर्शादिनिषेधकाय नमः। ॐ स्त्रीप्रतिकृतिकरणनिषेधकाय नमः। ॐ नारीवेषधरस्पर्शादिनिषेधकाय नमः। ॐ ब्रह्मचर्यभङ्गवाक्यनिषेधकाय नमः। ॐ स्त्रीसामीप्यनिषेधकाय नमः। ॐ आपत्कालस्पर्शविधात्रे नमः। ॐ रसनेन्द्रियजयविधात्रे नमः। ॐ भिक्षानियमविधात्रे नमः। ॐ शास्त्राभ्यासादिविधात्रे नमः। ॐ लशुनादिभक्षणनिषेधकाय नमः। ॐ विप्रकर्मविधात्रे नमः। ॐ साधुधर्मविधात्रे नमः। ॐ सर्वेन्द्रियजयविधात्रे नमः। ॐ न्यासरक्षणादिनिषेधकाय नमः। ॐ एकाकिगमननिषेधकाय नमः। ॐ अनर्घ्यादिवस्त्रनिषेधकाय नमः। ॐ व्यर्थकालक्षपणनिषेधकाय नमः। ॐ पुंपरिवेशकगृहभोजनविधात्रे नमः। ॐ स्वयंपाकविधात्रे नमः। ॐ परमहंसवृत्तिविधात्रे नमः। ॐ ताम्बुलादित्यागविधात्रे नमः। ॐ श्राद्धादिभोजननिषेधकाय नमः। ॐ दिवास्वापादिवर्जकाय नमः। ॐ खट्वाशयनवर्जकाय नमः। ॐ गाल्यादिसहनविधात्रे नमः। ॐ दूतादिकर्मनिषेधकाय नमः। ॐ संक्षिप्तसर्वधर्मलेखकाय नमः। ॐ सर्वकामदपत्रीलेखकाय नमः। ॐ शिक्षापत्र्यनुसरणविधात्रे नमः। ॐ चतुर्वर्गप्राप्तिबोधकाय नमः। ॐ अननुगबहिष्कारिणे नमः। ॐ दैनिकपाठादिविधात्रे नमः। ॐ मद्वाणीमद्रूपकथकाय नमः। ॐ अधिकारिदानविधात्रे नमः। ॐ शिक्षापत्रीलेखकालबोधकाय नमः। ॐ अखिलमङ्गलकामयित्रे नमः। इति श्रीहरिकृष्णमहाराजकृपया दासानुदासगोपालभक्तप्रणीता शिक्षापत्रीनामावली सम्पूर्णा।